निरन्तर नमो वागसुत्तया चिकृताश्रयः मुक्तितस्वेदं हृद्रूपस्वेदत् विभावनः गरुडाहारितस्वेदं हृद्भूतयतु भूतरः भद्रास्व वर्षनिलयो भयहारि शुभाश्रयः भद्रश्रीवत्सहाराढ्यः पञ्चरात्र प्रवर्तकः भक्तात्मवनो हार्तोऽङ्गुष्ठ प्रमाणवान् स्वधा ससदकृताकृत्ये दन्मित्रारिषु योजयन् प्राणान् उदक्रामयन् ऊरीकृतप्रारब्धलोपनः लग्यैव शिक्षया पापमशेषमभिनिर्नुतन् श्रेस्थूनक्षोभदो भूत सूक्ष्मैः सूक्ष्मवपुः सृजन् निरङ्कुशकृभापूरो नित्यकल्याणकारकः मूर्धन्यनाट्यस्वान्तासान् ब्रह्मरन्ध्रादुतच्छयन् उपासनपरान् सर्वान् प्रारब्धमनुभावयन् सर्वप्रारब्धदेहान्ते भ्यन्तिमस्मरणं तिसन् प्रभेदुषां बेजुषां स यमतृष्टिमभावयन् दिव्यदेहप्रदः सूर्यं द्वारयन् मोक्षमेयुषाम् आदिवागिकसत्कारान् आत्मन्याभात्यमानयन् सर्वान् ऋतुभुजः सस्वत्प्राप्तानि प्रदापयन् दुरन्तमाया गान्धारं त्रिदं योगेन लङ्घयन् स्वायत्सुदर्शविवितविद्यन्ते नात्मना नयन् सीमान्तसिन्धुविरजां योगे नोत्तारयन् वसी अमानवस्य देवस्य करं शिरसि तारयन् अनादिवासनां दून्वन् वैकुण्ठाप्त्या सलोकयन् अहेयमङ्गलोता रतनुता नात्सरूपयन्